यूक्रेनदेशे भारतीयान् निष्कासयितुं प्रशासनस्य ऑपरेशन गंगा इति अभियानं प्रवर्तते। रोमानिया हंगरी देशयोः राजधानीतः विधीयते भारतीयानां स्वदेश प्रत्यावर्तनम्। भूरि छात्राः विशेष विमानद्वारा भारतं सम्प्राप्ताः। अमेरिका देशेन यूक्रेनस्य कृते सैन्य सहायतार्थं $300 मिलियन मूल्यात्मकः धनराशिः प्रख्यापितः। जर्मनी देशः अपि आयुधानि प्रेषयिष्यति। नीदरलैंड देशः अपि शस्त्रास्त्राणि प्रेषयिष्यति। यूक्रेन देशे स्थितिः आपीडपूर्णा। रूस यूक्रेनयोः सैन्यभटानां मध्ये संघर्षः प्रवर्तते। राजधानी कीव नगरे सोमवासरं यावत् समेधितः सञ्चाररोधादेशः। उत्तरप्रदेशे विधानसभा निर्वाचनानां पञ्चमचरणस्य कृते मतदानम् आरब्धम्। 12 जनपदानां 61 विधानसभा क्षेत्रेषु मतदानं विधीयते। प्रधानमंत्री नरेंद्र मोदी मन की बात इति मासिक कार्यक्रमे निज विचारान् विनिमयीकरिष्यति। कार्यक्रमः अयं प्रातः 11 वादने प्रसारयिष्यते। भारतेन द्वितीयायां 20-20 क्रिकेट स्पर्धायां श्रीलंकादलं 7 क्रीडकैः पराभूतम्। भारत श्रीलंका देशयोर्मध्ये तृतीया अन्तिमा च स्पर्धा अन्ताराष्ट्रिय 20-20 क्रिकेट स्पर्धा अद्य धर्मशालायां क्रीडयिष्यते। FIH हॉकी प्रो लीग इति स्पर्धायां भारतीय पुरुष दलस्य विजय प्रकरणम् अग्रे प्रवर्तते। स्पेन दलं विरुध्य अंकत्रयेण पश्चीभूय अपि पुनः अधिगतः विजयः। तत्रैव महिला दलेन स्पेन दलं पराभूतम्। अभिवादये, अहमस्मि शिक्षा। अत्र भवतां भवतीनां च स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ वार्ताः। यूक्रेन देशं विरुध्य रूस देशस्य सैन्याभियानं निरन्तरं प्रवर्तते। अत्रान्तरे भारत सर्वकारः यूक्रेन देशे अवरुद्धान् भारतीयान् उद्धर्तुं सजवं कार्यं कुरुते। यूक्रेनतः भारतीयानां ससुरक्षम् उद्धारार्थं भारतेन ऑपरेशन गंगा इति अभियानं प्रचाल्यते। रोमानिया देशस्य राजधान्याः बुखारेस्टतः द्वितीयं विमानं 250 भारतीय नागरिकान् आदाय दिल्ली विमानपत्तनं सम्प्राप्तमस्ति। केंद्रीय नागरिक उड्डयन मंत्री ज्योतिरादित्य सिंधिया, विदेश मंत्री वी मुरलीधरनः च बुखारेस्टस्य मार्गेण यूक्रेनतः सुरक्षित निष्कासितानां भारतीय नागरिकानां दिल्ली विमानपत्तने स्वागतं कृतवन्तौ। ज्योतिरादित्य सिंधिया उक्तवान् यत् प्रशासनस्य अभियानं तावत् पर्यन्तं प्रचलिष्यति यावत् पर्यन्तं समेषां नागरिकाणां भारत प्रत्यावर्तनं न भवेत्। यूक्रेनस्य वायुक्षेत्रं विमानानां सामान्य गमनागमनार्थं पिहितमस्ति। अतः एव तत्र निरुद्धाः भारतीयाः रोमानिया सीमातः राजधानीं बुखारेस्ट नगरीं समानीताः आसन्। सममेव 44,200 भारतीय नागरिकान् समादाय तृतीय विमानम् अद्य हंगरी देशस्य राजधानी बुडापेस्टतः दिल्ली सम्प्राप्स्यति। विदेश मन्त्रिणा एस जयशंकरेण निगदितं यत् ऑपरेशन गंगा इति अभियानान्तर्गतं तृतीयं विमानं बुडापेस्टतः दिल्लीम् आगमिष्यति। इतः प्राक् यूक्रेन देशे अवरुद्धान् भारतीय नागरिकान् समादाय एयर इंडिया विमान समवायस्य एकं विशेषं विमानं रोमानिया देशस्य राजधानीतः बुखारेस्ट इत्यतः ह्यः रात्रौ मुम्बईं सम्प्राप्तमस्ति। केन्द्रीय मन्त्री पीयूष गोयलेन भारतीय नागरिकाणां मुम्बई विमानपत्तने स्वागतं विहितम्। सः उक्तवान् यत् प्रशासनं नागरिकाणां सुरक्षां सन्निश्चेतुम् अभियानत्वेन कार्यं कुरुते।
यूक्रेनदेशे राजधान्यां निषेधाज्ञा सम्प्रति वरिवर्धते। रूसदेशीय सेना कीव नगरस्य निकटवर्ती, अत एव तत्रत्येन महापौरेण विटाली क्लिट्स्को वर्येण प्रोक्तं यत् सञ्चाररोधादेशः समये जनैः गृहे एव स्थातव्यम्। अवधेयास्पदं वर्तते यत् यूक्रेनदेशे दिनत्रयात् रूससैन्याक्रमणं सजवं प्रवर्तते। यूक्रेन देशस्य राष्ट्रपतिः वोलोदिमिर ज़ेलेन्स्की यूक्रेन संकटस्य मध्ये संयुक्त राष्ट्र महासचिवस्य एंटोनियो गुटेरेस इत्यमुना साकं सम्भाषितमस्ति। अस्मिन् विषये यूक्रेन देशस्य राष्ट्रपतिः ज़ेलेन्स्की प्रतिपादितवान् यत् संयुक्त राष्ट्र महासचिवेन साकं सम्भाषणावसरे अमुना प्रोक्तं यत् आक्रामक देशस्य UNSC इत्यत्र मतप्रयोगाधिकारस्य निरसनार्थं निवेदितम्। अनेन साकं यूक्रेनदेशे सञ्जात नरसंहारस्य कृते रूसस्य उत्तरदायित्वनिर्धारणे सबलमुक्तवान्। संयुक्तराष्ट्रमहासचिवेन यूक्रेनस्य राष्ट्रपतये ज़ेलेन्स्की वर्याय मानवीय सहायतार्थं संयुक्तराष्ट्रस्य दृढसङ्कल्पः अवगतीकारितः। अमुना सूचितं यत् UN मंगलवासरे यूक्रेनदेशे मानवीय कार्याणां कृते निधिदानार्थम् एकाम् अध्यर्थना करिष्यति। उत्तरप्रदेशस्य नैर्वाचनिक रणः अधुना पंचमे चरणे सम्प्राप्तः, यत्र अद्य पंचमे चरणे 12 जनपदानाम् 61 विधानसभासनेषु मतदानं भविष्यति। अत्रेदं विशिष्टमस्ति यत् एतानि क्षेत्राणि अवधस्य पूर्वाञ्चलस्य च भौगोलिकक्षेत्रेषु स्थितानि सन्ति। एतेषु 13 आसनानि अनुसूचित जातीनां कृते सुरक्षितानि सन्ति। पंचमे चरणे रायबरेल्याः एकस्मिन् आसने, चित्रकूट जनपदस्य आसनद्वये, एमटी जनपदस्य पदस्य आसनस्य चतुष्टये, सुल्तानपुर जनपदस्य आसन पंचके, प्रतापगढ़ जनपदस्य आसन सप्तके, कौशाम्बी जनपदस्य आसनत्रये, इलाहाबाद जनपदस्य आसन द्वादशके, बाराबांक्याः आसन षट्के, फैजाबादस्य आसन पंचके, बहराइच आसन सप्तके, श्रावस्त्याः आसन द्वये, गोंडायाः आसन सप्तके दानानि भविष्यन्ति। मणिपुरे प्रथम चरणस्य कृते श्वः मतदानं भविष्यति। प्रथमे चरणे 5 जनपदानां 38 विधानसभा आसनेषु मतदानानि भविष्यन्ति। राज्ये प्रथम चरणस्य कृते निर्वाचन प्रसारः ह्यः अवरुद्धः अस्ति। मतदानविषये राज्य निर्वाचनायोगेन सर्वाः सज्जाः सम्पूरिताः सन्ति। प्रधानमंत्री नरेंद्र मोदी अद्य आकाशवाण्याः मन की बात कार्यक्रमे देश विदेशस्थैः श्रोतृजनैः साकं निज विचारां विनिमयीकरिष्यति। आकाशवाणी दूरदर्शनयोः सर्वासु वाहिनीषु सर्वेषु सञ्जालेषु अस्य कार्यक्रमस्य प्रसारणं भविष्यति। आकाशवाणी समाचारस्य, दूरदर्शन समाचारस्य, प्रधानमंत्री कार्यालयस्य, सूचना प्रसारण मन्त्रालयस्य च यूनालिका वाहिनीषु अपि च कार्यक्रमस्य साक्षात् प्रसारणं भविष्यति। अशेषेऽपि देशे अद्य पोलियो राष्ट्रिय सूच्यौषधीकरण दिवसः आमान्यते। केन्द्रीय स्वास्थ्यमन्त्री मनसुख मंडाविया ह्यः दिवसस्य अस्य शुभारम्भं कृतवान्। अस्य अन्तर्गतं 27 फरवरीतः मार्च मासस्य 2 दिनाङ्कं यावत् गृहं गृहं गत्वा पोलियो इत्यस्य औषधिः प्रदास्यते। कोरोना विभीषिकाम् अपाकर्तुं प्रभावकारी उपायरूपेण प्रारब्धस्य सूच्यौषधि अभियानान्तर्गते भारतेन अधुना पर्यन्तम् आहत्य 77,100 कोट्यधिक 40 लक्ष्य सूच्यौषधयः प्रदत्ताः सन्ति। तत्रैव ह्यः 21 लक्षतोऽप्यधिक कोविड सूच्यौषधयः प्रदत्ताः। भारत श्रीलंका देशयोर्मध्ये तृतीया अन्तिमा च स्पर्धा अन्ताराष्ट्रिय 20-20 क्रिकेट स्पर्धा अद्य धर्मशालायां क्रीडिष्यति। भारतम् एता स्पर्धा विजित्य श्रृंखला सर्वतोदृशा पूर्णतोदृशा च विजेतुं यतिष्यते। भारतेन द्वितीय स्पर्धायां श्रीलंका दलं 7 क्रीडकैः हानिपुरस्सरं पराज्य श्रृंखलाम् अग्रे अधिगता आसीत्। अध्येतमस्ति यत् 20-20 श्रृंखलायाः पश्चात् उभावपि देशौ निकषस्पर्धा खेलिष्यतः। प्रथमा निकषस्पर्धा मार्च 4 मोहाल्याम् आयोक्ष्यते। तत्रैव द्वितीया निकषस्पर्धा बंगलुरौ भविष्यति।
एतद् वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् भूयात् मङ्गलम्।